नमस्काराः बन्धवः। सिद्धान्तकौमुद्याः तिङन्तप्रकरणान्तर्गत भ्वादिप्रकरणपाठे विगते दधधातोः रूपाणि उक्तानि। तत्र लिटि लकारे या विशेष प्रक्रिया आसीत् एत्वाभ्यास लोप रूपा सापि सूत्र व्याख्यान पुरस्सरम् उक्ता। सर्वेषु लकारेषु रूपाणि अपि निगदितानि। अद्य अग्रे स्कुदि आप्रवणे इत्यमुं धातुम् आरभ्य अन्येषां धातूनां रूपाणि निगद्यन्ते। तत्र स्कुदि इति धातुः आप्रवणे अर्थे वर्तते। आप्रवणम् इत्यस्य अर्थः स्वयं ग्रन्थकृतः आप्रवणम् उत्प्लवनम् उद्धरणम् च। उत्प्लवनम् अर्थात उत्प्लुत्य गमनम्। यथा मण्डूक गतिर्भवति, मण्डूक प्लुति शब्देन प्रसिद्धा अस्ति। यथा च भयाक्रान्ताः हरिणाः उत्प्लुत्य गच्छन्ति। पठितमेव स्यात् कविकुलगुरुणा अभिज्ञानशाकुन्तले भयाक्रान्तस्य वेगेन धावतः हरिणस्य या गतिः वर्णिता अत्यन्तं मनोहारी वर्णनं तद् विद्यते। पश्योदग्रप्लुतत्वाद् वियति बहुतरं स्तोकमुर्व्यां प्रयाति। तस्मिन् अर्थे अयं धातुः वर्तते। किंच उद्धरणम् उद्धारः जानन्ति एव। अयं धातुः इदित् वर्तते। यतोहि अत्र अन्तिमः यः वर्णः ह्रस्वः इकारः सः इत्संज्ञकः अस्ति, अनुदात्तः अस्ति। अनुदात्तस्य इकारस्य इत्संज्ञा वर्तते। अतः अयं धातुः अनुदात्तेत वर्तते। अनुदात्तेत्वात् आत्मनेपदी अस्ति इति तु जानन्ति एव भवन्तः। परन्तु अत्र इदित्वस्य फलम् उच्यते। सूत्रमस्ति इदितो नुम् धातोः। अनेन सूत्रेण ये धातवः इदितः भवन्ति तेषां धातूनां नुमागमो भवति। इदितो नुम् धातुः इति सूत्रे त्रीणि पदानि सन्ति। इदितः षष्ठ्येकवचनान्तं, नुम् प्रथमैकवचनान्तं, धातोः इति षष्ठ्येकवचनान्तं। धातोः इत्यस्य विशेषणं वर्तते इदितः इति पदम्। अत्र बहुव्रीहि समासः अस्ति। इत् इत् यस्य स इदित्, तस्मात् इदितः तस्य इदितः। प्रथमस्य इत् इत्यस्य अर्थः ह्रस्वः इकारः। तपरः इकारः वर्तते। तेन तपरस्तत्कालस्य इत्यनेन सूत्रेण उच्चार्यमाण समकालस्य ह्रस्वस्य इकारस्य ग्रहणं भवति। अतः इत् इत्यस्य अर्थः ह्रस्वः इकारः। अद्वितीयः यः इत् सः इत् संज्ञकः इत्यस्मिन् अर्थे वर्तते। इत् अर्थात् ह्रस्वः इकारः, इत् अर्थात् इत् संज्ञकः यस्य धातोः स धातुः इदित्, तस्य इदितः धातोः किं भवति? तन्नुम् इत्ययम् आगमो भवति। यथा स्कुदि, अत्र इकारः ह्रस्वः अस्ति, स च इत्संज्ञकः अस्ति। अतः अयं धातुः इदित् वर्तते। इकारस्य इत्संज्ञायां लोपे च कृते स्कुद् इति अवशिष्यते। अस्य धातोः इदितो नुम् धातुः इति सूत्रेण
नुमागमो भवति। नुमि मकारः इत अस्ति, उपदेशे अन्त्यस्य हलः मकारस्य इत संज्ञा भवति। उकारः उच्चारणार्थः अस्ति, अतः तत्र नुमि नकारः अवशिष्यते। स च नकारः आगमिनः स्कुद इत्यस्य कुत्र कस्मिन् स्थाने भवेत् तत्र उक्तमेव विदचोन्त्यात् परः मितियः आगमो भवति, सः यस्य विहितः तस्य अन्त्यात् अचः परो भवति। स्कुद इत्यत्र एकः एव अच वर्तते उकारः, स एव व्यपदेशीवद् भावेन अन्त्यो भवति। तस्मात् उकारात् परः अर्थात् दकारात् पूर्वः नुमागमो भवति। नुमि कृते किं रूपं जातं? स्कुन्द इति। तत्र नकारस्य नश्चापदान्तस्य झलि इति सूत्रेण अपदान्तस्य नकारस्य झलि दकारे परतः अनुस्वारो भवति। अतस्य अनुस्वारस्य ययि परशवर्णः इत्यनेन परशवर्णे कृते पुनः नकारो भवति। यतो हि परः वर्णः अस्ति दकारः, तस्य सवर्णः अनुस्वारस्य स्थाने अनुनासिकः नकारो भवति। एवं च नुमि कृते सति स्कुन्द इति धातु रूपं जायते। तस्य स्कुन्द धातोः लटि प्रक्रियायां कश्चन विशेषो नास्ति। लटः स्थाने प्रथम पुरुषैक वचने आत्मनेपदे तादेशे तस्य सार्वधातुकत्वात् तस्मिन् परे शपि विकरणे कृते तत्र अकारः अवशिष्यते। स्कुन्द अत त प्रत्ययस्य टेः अकारस्य एत्वे वर्ण सम्मेलने स्कुन्दते इति रूपम्। एवं च लटि लकारे अस्य धातोः रूपाणि सन्ति। स्कुन्दते, स्कुन्देते, स्कुन्दन्ते, स्कुन्दसे, स्कुन्देथे, स्कुन्दध्वे, स्कुन्दे, स्कुन्दावहे, स्कुन्दामहे। लिटि या प्रक्रिया तत्र जानन्ति भवन्तः यत् हलादिः शेषः इत्यनेन अभ्यासे प्राप्तं हलादिशेषं बाधित्वा यत्र धातोः प्रथमः वर्णः शर् भवति तस्मात् परश्च खय भवति, तत्र हलादिशेषं बाधित्वा खय शिष्यते। आदिः यः शर् स लुप्यते। अत्र स्कुन्द धातौ आदिः वर्णः सकारः शर् वर्तते, तत्पूर्वकः खय वर्तते ककारः, अतः ककारः अवशिष्यते, सकारश्च लुप्यते। यथा स्कुन्द धातोः लिटि लिटः स्थाने तादेशे तस्य स्थाने एषादेशे अनुबंध लोपे स्कुन्द ए इत्यत्र धातोः द्वित्वे स्कुन्द स्कुन्द ए पूर्वस्य अभ्यास संज्ञायाम् अभ्यासे प्राप्तं हलादिशेषं बाधित्वा शर्पूर्वाः खयः इत्यनेन शर यः सकारः तत्पूर्वकः यः खय ककारः स ककारः शिष्यते। अन्ये ये हलः सन्ति सकारः नकारः दकारश्च एते त्रयोपि हलः लुप्यन्ते। तर्हि किम् अवशिष्टं? कु स्कुन्द ए अभ्यासे ककारस्य कुहोश्चुः इत्यनेन चुत्वे च वर्गादेशे चकारे कृते चु स्कुन्द ए चकारस्य अभ्यासे चर्च इत्यनेन चर्त्वे चकारे एव कृते चुस्कुन्द ए सम्मेलने चुस्कुन्दे इति रूपं सिद्धम्। एवं च लिटि रूपाणि भवन्ति चुस्कुन्दे, चुस्कुन्दाते, चुस्कुन्दिरे, चुस्कुन्दिसे, चुस्कुन्दाते, चुस्कुन्दिद्वे, चुस्कुन्दे, चुस्कुन्दिवहे, चुस्कुन्दिमहे। लुटि स्कुन्दिता, स्कुन्दितारौ, स्कुन्दितारः,
स्कुंदिता से, स्कुंदिता साठे, स्कुंदिता द्वे, स्कुंदिता हे, स्कुंदिता सुबहे, स्कुंदिता स्महे। लृटि स्कुंदिष्यते, स्कुंदिष्येते, स्कुंदिष्यन्ते, स्कुंदिष्यसे, स्कुंदिष्येते, स्कुंदिष्यद्वे, स्कुंदिष्ये, स्कुंदिष्यावहे, स्कुंदिष्यामहे। लोटी स्कुंदताम, स्कुंदेताम, स्कुंदन्ताम, स्कुंदस्व, स्कुंदेताम, स्कुंदध्वम, स्कुंदई, स्कुंदावहै, स्कुंदामहै। लङि अस्कुंदत, अस्कुंदेताम, अस्कुंदन्त, अस्कुंदथाः, अस्कुंदेताम, अस्कुंदध्वम, अस्कुंदे, अस्कुंदावहि, अस्कुंदामहि। विधिलिंगी स्कुंदेत, स्कुंदेयाताम, स्कुंदेरन, स्कुंदेथाः, स्कुंदेयाताम, स्कुंदेध्वम, स्कुंदेय, स्कुंदेवहि, स्कुंदेमहि। आशीर्लिंगी स्कुंदिशिष्ट, स्कुंदिशीयास्ताम, स्कुंदिशीरन, स्कुंदिशिष्ठाः, स्कुंदिशीयास्ताम, स्कुंदिशीध्वम, स्कुंदिशीय, स्कुंदिशीवहि, स्कुंदिशीमहि। लुङि अस्कुंदिष्ट, अस्कुंदिशाताम, अस्कुंदिशत, अस्कुंदिष्ठाः, अस्कुंदिशाताम, अस्कुंदिध्वम, अस्कुंदिध्वम, अस्कुंदिशे, अस्कुंदिष्वहि, अस्कुंदिष्महि। लृङि अस्कुंदिष्यत, अस्कुंदिष्येताम, अस्कुंदिष्यन्त, अस्कुंदिष्यथाः, अस्कुंदिष्येताम, अस्कुंदिष्यध्वम, अस्कुंदिष्ये, अस्कुंदिष्यावहि, अस्कुंदिष्यामहि। एवं अग्रे धातुरस्ति श्वेदि श्वैत्ये। श्वैत्यम श्वेतीकरणम, कुड्यानां भित्तीनां श्वेतीकरणम यद् भवति तत् अत्र धातोः अर्थरूपेण गृहीतः अस्ति। श्वेतीकरणे अथवा श्वेती भवने अयं धातुः अस्ति, अकर्मकः अस्ति। अयमपि स्कुदि धातुवत् इदित वर्तते, अतः अस्यापि नुमागमो भवति। नुमागमे कृते स्विन्द इति धातु रूपम जायते। तस्य लटि श्विन्दते, श्विन्देते, श्विन्दन्ते, श्विन्दसे, श्विन्देथे, श्विन्दद्वे, श्विन्दे, श्विन्दावहे, श्विन्दामहे। अत्र धातौ आदि वर्णः तु शर वर्तते, परंतु तस्मात् परः यः वर्णः वकारः स खय नास्ति, अतः खयः शेषः अत्र न भवति। अत्र तु आदेः शकारः एव अवशिष्यते, हलादि शेष एव भवति। अतः लिटि लकारे श्विन्द इत्यस्य द्वित्वे श्विन्द श्विन्द इत्यत्र अभ्यासे षि इति अवशिष्यते। अन्ये वर्णाः लुप्यन्ते, नकारः दकारश्च लुप्यते बकारूपी। तेन लिटि रूपाणि भवन्ति शिश्विन्दे, शिश्विन्दाते, शिश्विन्दिरे, शिश्विन्दिशे, शिश्विन्दाते, शिश्विन्दिद्वे, शिश्विन्दे, शिश्विन्दिवहे, शिश्विन्दिमहे। लुटि श्विन्दिता, श्विन्दितारौ, श्विन्दितारः, श्विन्दितासे, श्विन्दिताशाते, श्विन्दिताद्वे, श्विन्दिताहे, श्विन्दितास्महे, श्विन्दितास्महे। लिटि श्विन्दिष्यते, श्विन्दिष्येते, श्विन्दिष्यन्ते, श्विन्दिष्यसे, श्विन्दिष्येते, श्विन्दिष्यद्वे, श्विन्दिष्ये, श्विन्दिष्यावहे, श्विन्दिष्यामहे। लोटि श्विन्दतां, श्विन्देतां, श्विन्दन्तां, श्विन्दस्व, श्विन्देतां, श्विन्दध्वं, श्विन्दै, श्विन्दावहै, श्विन्दामहै। लङि अश्विन्दत, अश्विन्देताम्, अश्विन्दन्त, अश्विन्दथा, अश्विन्देताम्, अश्विन्दध्वम्, अश्विन्दे, अश्विन्दावहि, अश्विन्दामहि। विधिलिङि श्विन्देत, श्विन्देयातां, श्विन्देरन्, श्विन्देथा, श्विन्देयातां, श्विन्दे, श्विन्दध्वम्, श्विन्दे, श्विन्दावहि।
श्विन्देत श्विन्देयातां श्विन्देरन् श्विन्देथा श्विन्देयातां श्विन्देध्वं श्विन्देय श्विन्देवहि श्विन्देमहि आशीर्लिंगी श्विन्दिशिष्ट श्विन्दिशीयास्तां श्विन्दिशीरन् श्विन्दिशिष्ठाः श्विन्दिशीयास्तां श्विन्दिशीध्वं श्विन्दिशीय श्विन्दिशीवहि श्विन्दिशीमहि लुङि अश्विन्दिष्ट अश्विन्दिशाताम् अश्विन्दिशत अश्विन्दिष्ठाः अश्विन्दिशाताम् अश्विन्दिध्वम् अश्विन्दिध्वम् अश्विन्दिशि अश्विन्दिष्वहि अश्विन्दिष्महि लृङि अश्विन्दिष्यत अश्विन्दिष्येताम् अश्विन्दिष्यन्त अश्विन्दिष्यथाः अश्विन्दिष्येताम् अश्विन्दिष्यध्वम् अश्विन्दिष्ये अश्विन्दिष्यावहि अश्विन्दिष्यामहि। एवं श्विन्द धातोः रूपाणि निगदितानि अग्रे धातुः वर्तते वदि अभिवादन स्तुत्योः। अयमपि इदित् धातुः अस्ति इदित्वात् नुमागमो भवति इदितो नुम् धातुः इति सूत्रेण नुमागमे कृते वन्द इति धातुः भवति। अस्य धातोः अर्थः अस्ति अभिवादनम् स्तुतिश्च। अभिवादनम् अर्थात् प्रणामः। अभिवदनम् भवति आशीर्वचनम्। अभिवदनम् नाम आशीर्वचनम्। आशीषः कदा प्रदीयन्ते यदा प्रणम्यते। यदा गुरुः शिष्येण प्रणम्यते तदा गुरुणा शिष्याय आशीषः प्रदीयन्ते। अभिवदनम् आशीर्वचनम् तत् प्रयोजकी भूतः व्यापारः अभिवादनम् अर्थात् प्रणामः। आशीर्वचनस्य हेतुः प्रणामः अतः अभिवादनं प्रणामः भवति। यदा शिष्यः गुरुं प्रणमति अभिवादयेऽहं देवदत्तः भो आचार्य एवं उक्त्वा देवदत्तः शिष्यः गुरुं प्रणमति। किं वदति? अभिवादयेऽहं देवदत्तः। तदनन्तरं गुरुः शिष्याय आशीर्वादं प्रयच्छति। किं वदति गुरुः? आयुष्मान् एधि देवदत्त। इदम् आशीर्वचनम् अस्ति। हे देवदत्त त्वम् आयुष्मान् भव दीर्घायुर्भव। एवं अभिवादने अर्थे एवं धातुः वर्तते स्तुतौ च। स्तुतिः गुणकथनम्। देवानां स्तुतिः अस्माभिः क्रियते तो स्तूयमानोऽप्यगुणो विभुर्विजयतेतराम् इत्युक्तम्। अयं धातुः संस्कृत वाङ्मये अतितरां प्रयुक्तः वर्तते। सर्वेषु मंगलाचरणेषु सर्वासु स्तुतिषु तेषु श्लोकेषु पद्येषु अस्य धातोः प्रयोगः। एकस्मिन् श्लोके 8 वारं प्रयोगः वर्तते अस्य धातुः एकस्मिन्नेव श्लोके। स्मरन्ति तं श्लोकं? स्मरन्तु। वन्दे देवमुमापतिं सुरगुरुं वन्दे जगत्कारणं। प्रतिचरणं वारद्वयं प्रयोगः वर्तते। अन्ते वन्दे शिवं शङ्करं। 8 वारं वन्दे इति शब्दस्य प्रयोगः वर्तते। वन्दे वन्दारु वन्दार वन्दे वन्दारु मन्दार मिन्दुभूषण नन्दनम् अमन्दानन्द सन्दोह बन्धुरं सिन्धुराननम्। गणपति वंदना वर्तते। राष्ट्रगीतिकायां वन्दे मातरम् इत्यस्य पौनःपुन्येन प्रयोगः आवृत्तिः वर्तते। वन्दे मातरम् सुजलां सुफलां शश्मलयज शीतलां
शस्य श्यामलां मातरम वंदे मातरम। बहुशः प्रयोगः पदे पदे प्रयोगः दृश्यते अस्य धातोः। भवतु नाम वंद इति धातोः लटि रूपाणि भवन्ति। वंदते, वंदेते, वंदन्ते, वंदसे, वंदेते, वंदद्वे, वंदे, वंदावहे, वंदामहे। लिटि वंद इत्यस्य द्वित्वे कृते पूर्वस्य अभ्याससंज्ञायां तत्र हलादिशेषे व इति अवशिष्यते। ववन्दे, ववन्दाते, ववन्दिरे, ववन्दिषे, ववन्दाते, ववन्दिद्वे, ववन्दे, ववन्दिवहे, ववन्दिमहे। लुटि वन्दिता, वन्दितारौ, वन्दितारः, वन्दितासे, वन्दितासाते, वन्दिताद्वे, वन्दिताहे, वन्दितास्महे, वन्दितास्महे। लिटि वन्दिष्यते, वन्दिष्येते, वन्दिष्यन्ते, वन्दिष्यसे, वन्दिष्येते, वन्दिष्यद्वे, वन्दिष्ये, वन्दिष्यावहे, वन्दिष्यामहे। लोटि वन्दतां, वन्देतां, वन्दन्तां, वन्दस्व, वन्देतां, वन्दध्वं, वन्दै, वन्दावहै, वन्दामहै। लङि अवन्दत, अवन्देताम्, अवन्दन्त, अवन्दथा, अवन्देताम्, अवन्दध्वम्, अवन्दे, अवन्दावहि, अवन्दामहि। विधिलिङि वन्देत, वन्देयातां, वन्देरन्, वन्देथा, वन्देयाथां, वन्देध्वम्, वन्देय, वन्देवहि, वन्देमहि। आशीर्लिङि वन्दिशिष्ट, वन्दिशीयास्तां, वन्दिशीरन्, वन्दिशिष्ठाः, वन्दिशीयास्तां, वन्दिषेध्वम्, वन्दिशीय, वन्दिशीवहि, वन्दिशीमहि। लुङि अवन्दिष्ट, अवन्दिशाताम्, अवन्दिशत, अवन्दिष्ठाः, अवन्दिशाथाम्, अवन्दिध्वम्, अवन्दिढ्वम्, अवन्दिषि, अवन्दिष्वहि, अवन्दिष्महि। लृङि अवन्दिष्यत, अवन्दिष्येताम्, अवन्दिष्यन्त, अवन्दिष्यथाः, अवन्दिष्येताम्, अवन्दिष्यध्वम्, अवन्दिष्ये, अवन्दिष्यावहि, अवन्दिष्यामहि। एवं भदि कल्याणे सुखे च अयमपि इदित् वर्तते। इदित्वात् लुमि कृते बन्ध इति धातुर्भवति। अयं कल्याणे अर्थे सुखे अर्थे च वर्तते। रूपाणि तथैव यथा बन्ध धातोः तथैव बन्ध धातोः केवलं वकारस्य स्थाने भकारः अत्र अस्ति। बन्धते, बन्देते, बन्धन्ते, बन्धशे, बन्देते, बन्धद्वे, बन्धे, बन्धावहे, बन्धामहे। लिटि द्वित्वे कृते हलादिशेषे भकारस्य अभ्यासे जस्त्वं भवति बकारः। बभन्दे, बभन्दाते, बभन्दिरे, बभन्दिषे, बभन्दाते, बभन्दिद्वे, बभन्दे, बभन्दिवहे, बभन्दिमहे। लुटि बन्दिता, बन्दितारौ, बन्दितारः, बन्दितासे, बन्दिताशाते, बन्दिताद्वे, बन्दिताहे, बन्दितास्महे, बन्दितास्महे। लिटि बन्दिष्यते, बन्दिष्येते, बन्दिष्यन्ते, बन्दिष्यसे, बन्दिष्येते, बन्दिष्यद्वे, बन्दिष्ये, बन्दिष्यावहे, बन्दिष्यामहे। लोटि बन्धतां, बन्देतां, बन्धन्तां, बन्धस्व, बन्देतां, बन्धध्वं, बन्दै, बन्दावहै, बन्दामहै। लङि अबन्धत, अबन्देतां, अबन्धन्त, अबन्धथा, अबन्देतां, अबन्धध्वम्, अबन्धे, अबन्दावहि, अबन्दामहि। विधिलिङि बन्देत, बन्देयातां, बन्देरन्, बन्देथा, बन्देयातां, बन्देध्वम्, बन्देय, बन्देवहि, बन्देमहि। आशीर्लिङि बन्दिशिष्ट, बन्दिशीयास्तां, बन्दिशीरन्, बन्दिशिष्ठा, बन्दिशीयास्तां, बन्दिशीध्वम्, बन्दिशीय, बन्दिशीवहि, बन्दिशीमहि। लुङि
अभन्दिष्ट अभन्दिशाताम् अभन्दिशत अभन्दिष्ठा अभन्दिशाताम् अभन्दिध्वम् अभन्दिध्वम् अभन्दिषि अभन्दिष्वहि अभन्दिष्महि लृङि अभन्दिष्यत अभन्दिष्येताम् अभन्दिष्यन्त अभन्दिष्यथा अभन्दिष्येताम् अभन्दिष्यध्वम् अभन्दिष्ये अभन्दिष्यावहि अभन्दिष्यामहि। अन्ये समयः सञ्जातः अस्ति तर्हि अत्र पाठविरामः कर्तव्यः। श्वः मदि धातोः रूपाणि वक्ष्यन्ते। भवतु। ओम शांति शांति शांति।